अष्टलक्ष्मीस्तोत्रम् आदिलक्ष्मी सुमनसवन्दितसुन्दरि माधवि चन्द्रसहोदरि हे ममये मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुळभाषिणि वेदनुदे पङ्गजवासिनि देवसुपूजितसद्गुणवर्षिणि शान्तियुधे जय जय हे मधुसूदनकामिनि आदिलक्ष्मी परिपालय मां धान्यलक्ष्मी अयिकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्द्रनिवासिनि मन्द्रनुदे मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुदे जय जय हेमधुसूदनकामिनि धान्यलक्ष्मी सदा पालय मा धैर्यलक्ष्मी जयवरवर्षिणि वैष्णविभार्गविमन्त्रस्वरूपिणि मन्द्रमयी सुरगुणपूजितशीघ्रफल ज्ञानविकासिनि शास्त्रनुदे भवभयहारिणि पापविमोचनि साधु जनाश्रितपादयुदे जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि परिपालय गजलक्ष्मि जय जय दुर्गदिनाशिनि कामिनि सर्वबलप्रदशास्त्रमयी रथगचतुरगपदादिसमावृतपरिजनमण्डितलोकनुदे हरिहरब्रह्मसुपूजितसेवित तापनिवारिणि पादयुदे जय जय हे हेमधुसूदनकामिनि गजलक्ष्मिरूपेण पालय मां सन्तानलक्ष्मि ऐगवाहिनि मोहिनि चक्रिणि रागविवर्तिनि ज्ञानमयी गुणगणवारधिलोकहितैषिणि सुरसप्तभूषितगाननुदे सकलसुरासुरदेवमुनीश्वर मानववन्दितपादयुदे जय जय हे मधुसूदनकामिनि सन्दानलक्ष्मि त्वं पालय जयकमलासिनि सद्गदिदायिनि ज्ञानविकासिनि गानमयि अनुदिनमर्चिदकुङ्कुमधुसरभूषित वासिदवाद्यनुदे कनकधरास्तु दिवैभवन्दित शङ्करदेशिकमान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मी सदा पालय मां विद्यालक्ष्मि सुरेश्वरि भारति भार्गवि रत्नमये मणिमयभूषितकर्णविभूषणशान्तिसमावृतहास्यमुखे नवनितिदायिनि कलिमलहारिणि कामिदफलप्रदहस्तयुधे जय जय हे कामिनि विद्यालक्ष्मी सदपालय माम् धनलक्ष्मि धीमि धीमि दिं दिमि दिं दिमि दिं दिमि दुन्दुभिनादसुपूर्णमये घुमघुमघु गुमघु गुमघुङ्गुम खुं, खुं, शङ्घनिनादसुवाद्यनुदे वेदपुराणिसुपूजितवैदिकमार्गप्रदर्शयुते जय जय हेमधुसूदनकामिनि धनलक्ष्मीरूपेणा पालय मां फलश्रुति अष्टलक्ष्मी नमस्तुभ्यम् वरदे कामरूपिणी विष्णुवक्षस्थलारूढे भक्तमोक्षप्रदायिनी शङ्खचक्रगदाहस्ते विश्वरूपिणी ते जय जगन्मात्रे च मोहिन्ये मङ्गलं शुभमङ्गलम्